मुञ्चति मुञ्च निद्राम् श्रीमन्वराहनृहरे तव सुप्रभातम्। लक्ष्मीशतावकनगस्रवदम्बुधार स्वाप्लाविता सुरपतिप्रमुखादिगीशाः त्वद्दर्शनार्थमिह सन्ति कृपाधिनस्ते श्रीमन्वराहनृहरे तव सुप्रभातम्। नव्योल्लसद्वकुलचम्पकमल्लिकानामादाय सौरभभरन्त्वनिलः प्रभाति त्वत्पादपद्मयुगलस्य निषेवनाय श्रीमन्वराहनृहरे तव सुप्रभातम्। रम्याणि भर्म परिकर्म सुवर्मितानि दिव्यत्वदालय समुन्नत गोपुराणि रत्नायुतान्युदयभानुगभस्तिजालैः श्रीमन्वराहनृहरे तव सुप्रभातम्। सिन्ध्वात्मजा प्रिय तवालय मण्टपेऽस्मिन् भक्त्या पठन्ति विबुधाः निगमान् पुराणान्यद्।